गजाननं भूतगणादिसेवितं कपित्थजम्बूफलसारभक्षितम् उमासुतं शोकविनाशकारणं नमामि विघ्नेश्वरपादपङ्कजम्। सरस्वति नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयम् नमामि भगवत्पादं शङ्करं लोकशङ्करम्। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। दशश्लोकी ग्रन्थस्य चतुर्थः श्लोकः प्रचलति। आदौ चतुर्थं श्लोकं पठामः। न साङ्ख्यं न शैवं न तत्पाञ्चरात्रम् न जैनं न मीमांसकादेर्मतं वा। विशिष्टानुभूत्या विशुद्धात्मकत्वात् तदेको वशिष्ठः शिवः केवलोऽहम्। इदानीं सिद्धान्तबिन्दुग्रन्थम् अग्रे पश्यामः। तार्किकादीनां च मतं तत्त्वमसि अहं ब्रह्मास्मि अयमात्मा ब्रह्म सत्यं ज्ञानमनन्तं ब्रह्म इत्यादि श्रुतिबाधितम्। तार्किकादीनां मतं अन्येषां वादिनां यानि मतानि वर्तन्ते तानि मतानि श्रुतिप्रमाणविरुद्धानि भवन्ति इत्यतः सर्वाण्यपि तानि मतानि श्रुत्या बाधितानि भवन्ति। तार्किकादीनां मतं, तार्किकादीनाम् इत्युक्ते मीमांसकानां, जैनानां, पाशुपतानां सर्वेषामपि वेदान्तबहिर्भूतानां वादिनां मतं श्रुतिबाधितम्। कास्ताः श्रुतयः इति चेत् ताः श्रुतयः उदाह्रियन्ते। तत्त्वमसि, तत्त्वमसि इति जीवेश्वर ऐक्यं श्रुत्या प्रतिपाद्यते। तस्मात् यानि मतानि
जीवेश्वर भेदं स्वीकुर्वन्ति तानि अनेन वाक्येन बाधितानि भवन्ति। अहं ब्रह्मास्मि, अयमात्मा ब्रह्म इति त्रीणि महावाक्यानि। एतानि महावाक्यानि जीवब्रह्म भेदस्य बाधकानि भवन्ति। सत्यं ज्ञानमनन्तं ब्रह्म इदमपि जीवेश्वर भेदस्य बाधकं भवति। ब्रह्म अनन्तम् इत्युक्ते ब्रह्म भिन्नं किमपि नास्ति इत्यभिप्रायः। इत्यादि श्रुति बाधितम् इति स्पष्टम्। एकमेवाद्वितीयं ब्रह्म नेह नानास्ति किंचन इत्यादि श्रुति बाधितं च। एकम एव अद्वितीयं ब्रह्म अद्वितीयम् इत्युक्ते ब्रह्मणः द्वितीयं किमपि नास्ति। जीवः वा ब्रह्मणः भिन्नः कश्चन जीवो वा जगद्वा नास्ति। नेह नानास्ति किंचन, इह नाना नास्ति, द्वैतं नास्ति इत्यादि श्रुति बाधितं च। तार्किकादीनां मतम् एताभिः श्रुतिभिः बाधितं भवति। तस्मात् तेषां मतं न प्रमाणम्। भिन्नाभिन्नत्वं क्षणिकत्वं च आकाशवत् सर्वगतश्च नित्यः इत्यादि श्रुति बाधितम्। भिन्नाभिन्नत्वं ब्रह्म जीवात् भिन्नः भिन्नम् अभिन्नं च इति केषाञ्चिन्मतम् अस्माभिः पूर्वं दृष्टम्। तदपि मतं बाधितं भवति। आकाशवत् सर्वगतश्च इत्यनया श्रुत्या भिन्नाभिन्नत्वं बाधितं भवति। ब्रह्म सर्वगतम् इत्युक्ते सर्वस्मादपि ब्रह्म अभिन्नमेव इत्यभिप्रायः। सर्वव्यापी, तस्मात् तत्र भेदः नास्ति। ब्रह्मणि भेदः नास्ति। भेदाभावात् भिन्नाभिन्नत्वम् अपि वक्तुं न शक्यते। नित्यः इत्यनेन क्षणिकत्वं बाध्यते। क्षणिकत्वं सर्वं क्षणिकम् इति सौगतमतः अस्माभिर्दृष्टः। सौगतमतं दृष्टं। तत् सौगतमतं च नाम बौद्धमतं च बाधितं भवति। क्षणिकविज्ञानवादः इत्यादि श्रुति बाधितम्। अत्र सर्वेषां मतस्य असत्वे प्रतिज्ञाते विशुद्धात्मकत्वादिति हेतुः। विशुद्धात्मकत्वादिति मूले वर्तते, श्लोके वर्तते। श्लोकस्य पूर्वार्धः प्रतिज्ञारूपो भवति। एतेषां मतं न साधु, एतेषां मतं न प्रामाणिकम्। सांख्यं शैवं पाञ्चरात्रं जैनं
मीमांसकादेर्मतं वा न प्रामाणिकम् इति प्रतिज्ञा। तस्यां प्रतिज्ञायां हेतुः कः इति पृष्टे सति विशुद्धात्मकत्वात् इत्ययं हेतुत्वेन संबध्यते। तत्र सर्वेषां मतस्य असत्वे सांख्यादीनां सर्वेषां मतस्य असत्वे नाम अप्रामाणिकत्वे असमीचीनत्वे विशुद्धात्मकत्वादिति हेतु। विशुद्धात्मकत्वादित्युक्ते निर्विकल्पाद्वितीय चैतन्य रूपत्वात् इत्यर्थः। आत्मनः निर्विकल्प अद्वितीय चैतन्य रूपत्वात् इत्यर्थः। निर्विकल्पः आत्मा निर्विकल्पः, तत्र विकल्पाः न सन्ति, भेदाः न सन्ति। विकल्पः इत्युक्ते विपरीतत्वेन कल्पितः विकल्पः इत्यभिप्रायः। विपरीतत्वेन कल्पिताः नामरूपादयः विकल्पाः इत्युच्यन्ते। यत्र विकल्पाः सन्ति तत्रैव भेदः सम्भवति। यत्र विकल्पः नास्ति, नामरूपादिकं यत्र नास्ति, तत्र भेदावसरो नास्ति। तस्मात् यः निर्विकल्पः, यत् निर्विकल्पं तत् अद्वितीयं, तत्र भेदः नास्ति इति तत् अद्वितीयं भवति। तादृशं चैतन्यम् एव आत्मनः रूपम्, आत्मनः स्वरूपम्। तस्मात् निर्विकल्प अद्वितीय चैतन्य रूपत्वात् इत्यर्थः। विशुद्धात्मकत्वादित्यस्य अयमेव अर्थः। अत्रापि को हेतुः? आत्मा विशुद्धात्मकः, आत्मा शुद्धचैतन्य रूपः, आत्मा निर्विकल्प चैतन्य रूपः इत्यत्र को हेतुः? अत्र हेतुः विशिष्टानुभूत्या इति। विशिष्टानुभूत्या, विशिष्टा च असौ अनुभूतिः विशिष्टानुभूतिः। अनुभूतिः इत्युक्ते ज्ञानम्, वृत्तिरूपं ज्ञानम्। प्रायः अस्माभिरनुभूयमानानि ज्ञानानि सविकल्पकानि भवन्ति, नाम विकल्पविषयाणि भवन्ति। नामरूपादिमतः विषयस्य एव ज्ञानानि अस्माभिः सामान्येन अनुभूयन्ते। यथा घटज्ञानं, पटज्ञानं, पुस्तकज्ञानम् इत्यादीनि ज्ञानानि अस्माभिरनुभूयन्ते। किन्तु यदा वेदान्तवाक्यं श्रूयते तदा सामान्यज्ञानविलक्षणं, सविकल्पकज्ञानविलक्षणं किञ्चित् ज्ञानम् अस्माकं बुद्धौ जायते। इदमेव ज्ञानम् अखण्डाकारवृत्तिः इति शास्त्रे प्रसिद्धं वर्तते।
तदेव ज्ञानम् अत्र विशिष्टानुभूतिः इत्युक्ता वर्तते। विशिष्टा, अत्र विशिष्टा इत्यस्य अभिप्रायः सविकल्पकज्ञानविलक्षणम् इत्यभिप्रायः। सामान्यतः अनुभूयमानात् सविकल्पकज्ञानात् विलक्षणम् इदं ज्ञानम् इति विशिष्टशब्दस्य अभिप्रायः। विशिष्टा इत्युक्ते सविकल्पकानुभूतिभ्यो व्यावृत्ता या तत्त्वमस्यादिवाक्यजन्या अखण्डानुभूतिः तया इत्यर्थः। सविकल्पकानुभूतिभ्यो व्यावृत्ता, सविकल्पकज्ञानेभ्यः व्यावृत्ता काचन अनुभूतिः, वृत्तिरूपा अनुभूतिः। तत्त्वमस्यादिवाक्यजन्या इयम् अनुभूतिः तत्त्वमस्यादिवाक्यजन्या भवति, वाक्यप्रमाणजन्या भवति, वेदान्तप्रमाणजन्या भवति। तादृशी अनुभूतिः अखण्डानुभूतिः इत्युच्यते। अखण्डस्य ब्रह्मणः अनुभूतिः। अखण्डस्य इत्युक्ते भेदरहितस्य अद्वितीयस्य ब्रह्मणः ज्ञानम् तया इत्यर्थः। तया अनुभूत्या, तादृशेन ज्ञानेन, तादृशेन अनुभवेन एतद्वक्तुं शक्यते। एकमेव अद्वितीयं ब्रह्म अस्ति इत्येतत् विद्वदनुभवगम्यम्। यद्यपि अविदुषां तथा अनुभूतिर्नास्ति, तथापि विदुषां तथा अनुभूतिर्वर्तते। विद्वदनुभवात् एतज्ज्ञायते ब्रह्म विशुद्धात्मकम् इति। आत्मा विशुद्धात्मकः इत्यत्र अयं विद्वदनुभवः एव प्रमाणम्। तस्मात् विद्वदनुभवपूर्वकम् एतद्वक्तुं शक्यते आत्मा विशुद्धात्मकः इति। तेन सर्वव्यापकम् अद्वितीयं परमानन्दबोधरूपं च ब्रह्म इति सिद्धम्। तेन विशिष्टानुभूत्या ब्रह्मणः विशुद्धात्मकत्वात् सर्वव्यापकम् अद्वितीयं परमानन्दबोधरूपं च ब्रह्म, ब्रह्मणः इदं स्वरूपं सर्वव्यापकं ब्रह्म अद्वितीयं। केवलं सर्वव्यापकम् इत्युक्ते नैयायिकानां सांख्यानां मतेऽपि आत्मा सर्वव्यापकः। तस्मात् सांख्यादीनां व्यावृत्त्यर्थमुच्यते अद्वितीयम् इति। तेषां मते आत्मा सर्वव्यापकः, किन्तु आत्मा अद्वितीयः न भवति। बहवः आत्मानः सन्ति, तस्मात् सर्वव्यापकम् अद्वितीयम्। तत्र द्वितीयं किमपि नास्ति। परमानन्दबोधरूपम् आत्मनः स्वरूपम् एव परमानन्दः, बोधः च। परमानन्दः आत्मनः स्वरूपं भवति।
तार्किकाणां मते आत्मनः स्वरूपं परमानन्दः न भवति। यथा नैयायिकाः वदन्ति सुखम् इति आत्मनः कश्चन गुणः इति नैयायिकाः वदन्ति। कादाचित् कश्चन गुणः सुखम् इति नैयायिकाः मन्यन्ते। तेषां मते आत्मनः परमानन्दरूपत्वं न स्वीक्रियते, किन्तु अस्मन्मते तु आत्मा एव परमानन्दस्वरूपः। आत्मनः स्वरूपम् एव परमानन्दः। अपि च बोधरूपं, बोधः अपि आत्मनः स्वरूपम्। नैयायिकानां मते बोधः आत्मनः गुणः न स्वरूपम्, किन्तु अस्मन्मते तु आत्मनः स्वरूपम् एव बोधः। तस्मात् परमानन्दबोधरूपं च ब्रह्म इति सिद्धम्। एवं चतुर्थस्य श्लोकस्य व्याख्यानं समाप्तम्। इदानीं पञ्चमस्य श्लोकस्य सम्बन्धरूपेण कश्चन प्रश्नः उपस्थाप्यते। ननु स य एषोऽणिमा अणोरणीयान् इति ब्रह्मणः अणुत्वश्रुतेः अंगुष्ठमात्रः पुरुषः आराग्रमात्रो ह्यवरोऽपि दृष्टः इत्यादि श्रुति प्रतिपादित अणुत्वविशिष्टजीवाभिन्नत्वाच्च न ब्रह्मणः सर्वव्यापकत्वम् इत्याशङ्क्य ब्रह्मैवेदममृतं पुरस्तात् ब्रह्म पश्चात् ब्रह्म दक्षिणतश्चोत्तरेण अधश्चोर्ध्वं च प्रसृतं ब्रह्मैवेदं विश्वमिदं वरिष्ठं तदेतद्ब्रह्म अपूर्वम् अनपरम् अनन्तरमबाह्यम् इत्याद्याः श्रुतयः निर्विशेषमेव ब्रह्म प्रतिपादयन्तीति पूर्वोक्तमेव दृढयन्नाह। अत्र काचन आशंका पूर्वं स्थाप्यते। ननु पूर्वपक्षी आत्मा अणुपरिमाणः इति पूर्वपक्षी मन्यते। तत्र केचन श्रुत्याभासाः अपि सन्ति। श्रुत्याभासः इत्युक्ते आत्मनः अणुत्वे इयं श्रुतिः प्रमाणम् इति केचन चिन्तयेयुः। तस्मादेते श्रुत्याभासाः इत्युच्यन्ते। वस्तुगत्या एतेषां श्रुतीनां तादृशः अभिप्रायः नास्ति। तथापि स्थूलदृशा दृश्यमाणे तु एताः श्रुतयः आत्मनः अणुपरिमाणत्वं ब्रुवन्ति इति भासते। स य एषोऽणिमा, एषः अणिमा नाम अणुपरिमाणः इति पूर्वपक्षी ब्रूते। स य एषोऽणिमा इति श्रुतिः जीवस्य
आत्मनः अणुपरिमाणत्वं ब्रूते अणोरणीयान् आत्मा अणोः अपि अणीयान् अणोः अपि अणुतरः इति ब्रह्मणः अणुत्वश्रुतेः एवं ब्रह्मणः एव अणुत्वश्रुतिर्वर्तते न जीवस्य ब्रह्मणः एव अणुत्वश्रुतिर्वर्तते इति पूर्वपक्षी चिन्तयति। न केवलं ब्रह्मणः अणुत्वं श्रुतम् अपि च जीवस्यापि अणुत्वं क्वचित् दृश्यते। अंगुष्ठमात्रः पुरुषः अंगुष्ठमात्रः पुरुषः अंगुष्ठमात्रः इत्युक्ते अंगुष्ठपरिमाणः आराग्रमात्रो ह्यवरोऽपि दृष्टः आराग्रमात्रः जीवः आत्मा आराग्रमात्रः इति श्वेताश्वतरशाखे वर्तते। श्वेताश्वतरशाखायां श्वेताश्वतरशाखोपनिषदि इदं श्रूयते। आरा इत्युक्ते लोहशलाका काचन लोहशलाका यथा सूची वर्तते खलु सूचीसदृशी काचन लोहशलाका आरा इत्युच्यते। तस्य अग्रभागः अतिसूक्ष्मं भवति। तस्य अग्रभागः यथा अणीयान् भवति तथैव आत्मा अपि अणुपरिमाणः अवरोऽपि दृष्टः इत्यादि श्रुति प्रतिपादित अणुत्वविशिष्टजीवाभिन्नत्वाच्च। आदौ यद्वाक्यद्वयम् उपस्थापितं तत्र तु साक्षादेव ब्रह्मणः अणुत्वमुक्तम्। स य एषोऽणिमा इति अणोरणीयान् इति च साक्षादेव ब्रह्मणः अणुत्वमुक्तम्। किन्तु अत्र अंगुष्ठमात्रः पुरुषः आराग्रमात्रो ह्यवरोऽपि दृष्टः इति द्वाभ्यां श्रुतिभ्यां जीवस्य अणुत्वं प्रतिपादितम्। जीवस्य अणुत्वं प्रतिपादितम्। ततः परं तत्त्वमसि इत्यादिभिर्वाक्यैः जीवस्य ब्रह्माभिन्नत्वम् उक्तम्। जीवस्य ब्रह्माभिन्नत्वं चेत् ब्रह्मणः अपि अणुत्वमायाति। जीवः अणु सह जीवः ब्रह्मणः अभिन्नः इति चेत् ब्रह्म अपि अणुरेव अणु एव अणुपरिमाणम् एव इत्यायाति। तदेव इहोच्यते इत्यादि श्रुति प्रतिपादित अणुत्वविशिष्टजीवाभिन्नत्वाच्च। श्रुतौ जीवस्य अणुत्वं प्रतिपादितम् तदभिन्नत्वात् ब्रह्मणः अपि अणुत्वम् इति परंपरया अपि ब्रह्मणः अणुत्वम् आयाति। ब्रह्मणः अणुत्वं श्रुत्या उपदिष्टं भवति। क्वचित् साक्षादेव ब्रह्मणः अणुत्वम् उपदिष्टम्, क्वचित् जीवस्य अणुत्वम् उपदिष्टम् जीवाभिन्नत्वात् ब्रह्मणः अपि अणुत्वम् उपदिष्टं भवति अर्थतः। इति ब्रह्मणः सर्वव्यापकत्वं न, ब्रह्म सर्वव्यापकं न भवितुमर्हति। अणुपरिमाणस्य ब्रह्मणः सर्वव्यापकत्वं नोपपद्यते इति आशंका। इत्याशंक्य
इति पूर्वपक्षः। तस्य उत्तरत्वेन सिद्धान्तिना उच्यते एवं न, ब्रह्मणः अणुत्वं नास्ति। कुतः? श्रुतौ बहुषु प्रदेशेषु ब्रह्मणः सर्वव्यापित्वम् एव प्रतिपादितं भवति। ब्रह्मैवेदममृतं पुरस्तात् यत् अमृतं ब्रह्म तत् ब्रह्म एव पुरस्तात् पूर्वस्यां दिशि वर्तते। ब्रह्म पश्चात् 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 दिशि वर्तते। ब्रह्म दक्षिणतः उत्तरेण अधश्च ऊर्ध्वं प्रसृतं ब्रह्मैव। विश्वम् इदं विश्वम् इदं समस्तं दृश्यमानं जगत् वरिष्ठं ब्रह्म एव इति मुण्डकवाक्यम्। तदेतद्ब्रह्मा पूर्वमनपरम् अनन्तरमबाह्यम्। ब्रह्म अपूर्वम् ब्रह्म एव सर्वव्यापी। तत्र पूर्वम् अपरम् अनन्तरम् अन्तरं बाह्यम् इत्यादयः भेदाः दिग्भेदः वा अंतर्बहिरूपेण भेदः वा ब्रह्मणि न सन्ति इति इत्याद्याः श्रुतयः। तत्र व्याख्याने अपूर्वम् इत्युक्ते कारणरहितम् इत्युक्तम्। ब्रह्म अपूर्वम् नाम ब्रह्मणः कारणं नास्ति। ब्रह्मणः पूर्वं यदासीत् कारणं तादृशं कारणं नास्ति। पूर्वम् इत्युक्ते कारणम् इत्यभिप्रायः। यथा पुत्रात् पूर्वं पिता आसीत् तस्य कारणत्वेन, तथा ब्रह्मणः पूर्वं किम् आसीत् इत्युक्ते ब्रह्मणः पूर्वं किमपि नासीत्। कारणं नास्ति, कारणरहितम्। अनपरं नाम कार्यरहितम् इत्यर्थः। अनन्तरं भेदकधर्म शून्यम्। ब्रह्मणि किमपि कोऽपि भेदकधर्मः नास्ति। यथा अस्माकं भेदकधर्माः, शरीरस्य भेदकधर्माः बहवः सन्ति। जात्यादयः, नामरूपादयः। किन्तु ब्रह्मणि कोऽपि भेदकधर्मो नास्ति। अबाह्यं कालादिरूप उपाधिशून्यम्। ब्रह्मणि कालादिरूपः उपाधिर्नास्ति। देशः वा कालः वा दिग्वा ब्रह्मणि नास्ति। ब्रह्मणः बहिर्भूतं ब्रह्मणः परिच्छेदकं किमपि नास्ति इत्यभिप्रायः। अनन्तरम् इत्युक्ते ब्रह्मणः अन्तः भेदकधर्मः नास्ति। अबाह्यम् इत्युक्ते ब्रह्मणः बहिः कोऽपि भेदकधर्मः नास्ति। इत्याद्याः श्रुतयः निर्विशेषम् एव ब्रह्म प्रतिपादयन्ति। निर्विशेषम् एव नाम भेदरहितम् एव ब्रह्म प्रतिपादयन्ति इति पूर्वोक्तम् एव दृढयन्नाह। पूर्वेषु श्लोकेषु यत् ब्रह्मतत्त्वं प्रतिपादितं, यद् ब्रह्मणः सर्वव्यापित्वं प्रतिपादितं, तदेव दृढयन् आह
पंचमं श्लोकम् आह। न चोर्ध्वन्न चाधो न चान्तर्न बाह्यम् न चोर्ध्वन्न चाधो न चान्तर्न बाह्यम् न मध्यं न तिर्यं न पूर्वापरादिक् वियद्व्यापकत्वाद् अखण्डैकरूपः तदेकोऽवशिष्टः शिवः केवलोऽहम्। न च ऊर्ध्वं ब्रह्मणः ऊर्ध्वभागः इति कश्चन भागः नास्ति। न च अधः अधः न च अन्तः न बाह्यं न मध्यं न तिर्यं। तिर्यं इत्युक्ते उपरि भागस्य अधोभागस्य च मध्ये यः भागः वर्तते सः भागः सः प्रदेशः तिर्यं इत्युच्यते। न पूर्वापरादिक् ब्रह्मणि पूर्वापरादिक् नास्ति। वियद्व्यापकत्वात् कुतः ब्रह्मणि एतत् सर्वं नास्ति इत्यत्र हेतुः वियद्व्यापकत्वात्। वियद्व्यापकत्वादित्यस्य द्वेधा व्याख्यानं वर्तते। वियद्वत् व्यापकत्वादित्येकं व्याख्यानम्, आकाशवद्व्यापकत्वादिति। अपरं व्याख्यानं वियतः अपि व्यापकत्वादिति। आकाशः व्यापकः तस्माद् आकाशादपि व्यापकत्वादिति अपरं व्याख्यानम्। अखण्डैकरूपः ब्रह्म अखण्डैकरूपः भेदरहितः एकः भेदरहितम् एकं ब्रह्मणः रूपम्। तदेकोऽवशिष्टः शिवः केवलोऽहम्। तदेकः अवशिष्टः सर्वस्यापि निषेधे यदवशिष्यते तादृशः शिवः केवलः अहम् अस्मि। व्याख्यानं पश्यामः। वियद्व्यापकत्वात् आकाशवत् सर्वगतश्च नित्यः इति श्रुतेः। वियद्व्यापकत्वादित्यस्य प्रथमं व्याख्यानं वियद्वत् वियत् इव व्यापकत्वादिति। वियत् इव व्यापकत्वात् आकाशः इव ब्रह्म व्यापकम्। तत्र प्रमाणम् आकाशवत् सर्वगतश्च नित्यः इति श्रुतेः। ब्रह्म आकाशवत् सर्वगतः इति प्रमाण श्रुतिवाक्यं वर्तते। अपरं व्याख्यानं वियतो व्यापकत्वादिति वा वियतः व्यापकत्वात् नाम आकाशादपि व्यापकत्वादिति।
वियतः इति पञ्चम्यन्तम् वियतः आकाशात् अपि ब्रह्म व्यापकम् तत्रापि श्रुतिप्रमाणं दृश्यते जायान् आकाशात् महतो महीयान् इत्यादि श्रुतेः तत्र श्रुतिद्वयं प्रदर्शितम् जायान् आकाशात् इति एकं श्रुतिवाक्यम् आत्मा आकाशादपि जायान् आकाशादपि व्यापकः व्यापकम् इत्यर्थः महतो महीयान् यत् लोके महत् वस्तु दृश्यते आकाशः वियत् सर्वस्मादपि महत् इति वक्तुं शक्यते लोके अनुभूयमानेषु पदार्थेषु ब्रह्म तस्मादपि महत् इति महतो महीयान् इत्यादि श्रुतेः एवं ब्रह्मणः अणुत्वं निरस्तम् ब्रह्म अणु इत्येतन्न सम्यक् तर्हि जीवः अणुर्वा इति चेत् जीवः अपि न अणुपरिमाणः कुतो जीवः न अणुपरिमाणः जीवस्य अणुपरिमाणः नास्ति इत्यत्र का युक्तिः इति चेत् एका युक्तिः इत्थं वर्तते यदि जीवः अणुः तर्हि अस्माकं शरीरे युगपदेव एकस्मिन् प्रदेशे शैत्यम् अपरस्मिन् प्रदेशे औष्ण्यं च अनुभवितुं न शक्येत यथा कश्चन नाभिपर्यन्तं गंगाजले निमग्नः वर्तते तत्र यदा मध्याह्ने ग्रीष्मकाले ग्रीष्मऋतौ मध्याह्ने अतीव उष्णं भवति तस्मिन् समये कश्चन गंगायां नाभिपर्यन्तं मग्नो वर्तते सः किम् अनुभवति नाभेः अधस्तात् सः शैत्यम् अनुभवति उष्णकाले अपि गंगाजलं शीतलं तिष्ठति तस्मात् नाभेरधस्तात् औष्ण्यम् अनुभवति नाभेरूर्ध्वभागे शिरसि नाभेरधस्तात् शैत्यम् अनुभवति नाभेरूर्ध्वभागे उष्णम् अनुभवति इत्युक्ते तस्य शरीरव्यापी संवेदना भवति शरीरव्यापिनी संवेदना भवति तस्मात् आत्मा अणुपरिमाणः न भवितुमर्हति इति वक्तुं शक्यते यदि आत्मा अणुपरिमाणः तर्हि शरीरस्य एकस्मिन्नेव प्रदेशे अनुभवः स्यात् किन्तु तथा नास्ति शरीरव्यापी अनुभवः अस्माकं सर्वेषामपि भवति यदा शरीरस्य एकस्मिन्नग्रे अनुभवो भवति युगपदेव शरीरस्य अपरस्मिन्नग्रे अपि अनुभवो भवति तस्मात् जीवः अणुपरिमाणः इत्येतन्न सम्यक् तदेव इह उच्यते जीवस्यापि
सकलदेहव्यापि चैतन्योपलब्ध्या सकलदेहव्यापि चैतन्यम् अस्माकम् उपलभ्यते युगपदेव शरीरस्य सर्वेषु अवयवेषु उपलब्धिर्भवति अनुभवो भवति तस्मात् जीवः अपि न अणुपरिमाण महत्त्वे अपि इत्युक्ते अणुपरिमाणाभावे अपि अनणुत्वे अपि इत्यभिप्रायः जीवः न अणु इति उपाधिधर्माध्यासेन यदि जीवः अणुपरिमाणो न भवति तर्हि जीवस्य अणुत्वप्रतिपादिकानां श्रुतीनां का गतिः जीवस्य अणुत्वप्रतिपादिकाः श्रुतयः सन्ति आराग्रमात्रो ह्यवरोऽपि दृष्टः अंगुष्ठमात्रः इत्याद्याः श्रुतयः सन्ति तासां का गतिः इति कश्चन पृच्छेत् तस्य उत्तरत्वेन एवमुच्यते यद्यपि स्वरूपतः जीवो नाणुः तथापि उपाधिवशात् उपाधिधर्म अध्यासेन जीवस्य अणुत्वं प्रतीयते इति उपाधिधर्माध्यासेन आराग्रमात्रत्वाभिधानात् उपाधिधर्माध्यासेन एव जीवस्य आराग्रमात्रं श्रुत्या अभिधीयते न तु स्वरूपेण जीवः आराग्रमात्रः इति श्रुत्यभिप्रायः बुद्धेर्गुणेनात्मगुणेन चैव ह्याराग्रमात्रो ह्यवरोऽपि दृष्टः इति श्रुतेः तत्र आराग्रमात्रः इति श्रुतिः संपूर्णतया पठ्यते चेत् एतदवगन्तुं शक्यते एकदेशेन पठ्यते चेदेव इयं शङ्का भवति किन्तु यदि श्रुतिः समग्रतया पठ्यते तदा ईदृशी शङ्का परिहृता भवति तत् कथमिति चेत् बुद्धेर्गुणेन आत्मगुणेन चैव इत्यस्ति आराग्रमात्रः इत्यस्मात् पूर्वं बुद्धेर्गुणेन आत्मगुणेन चैव इत्यस्ति तस्य व्याख्यानं अयं जीवः आत्मा बुद्धेर्गुणेन आराग्रमात्रो भवति बुद्धेर्गुणेन नाम बुद्धेः धर्मस्य अध्यासेन बुद्धिपरिमाणाध्यासेन जीवः आराग्रमात्रः प्रतीयते अथवा अंगुष्ठमात्रः प्रतीयते किन्तु आत्मगुणेन अवरः तत्र बुद्धेर्गुणेन इत्यस्य सम्बन्धः आराग्रमात्रः इत्यनेन सह भवति आत्मगुणेन इत्यस्य अवरोऽपि इत्यनेन सह सम्बन्धो भवति बुद्धेर्गुणेन आराग्रमात्रः आत्मगुणेन अवरः इति आत्मगुणेन इत्युक्ते स्वकीयेन स्वरूपेण इत्यभिप्रायः स्वरूपेण आत्मा अवरः अत्र अवरः इत्यस्य व्याख्यानं न विद्यते वरः यस्मात् इति अवरः इति अवरः इति बहुव्रीहि समासः न तु तत्पुरुष समासः यथा अनीशः इत्यस्ति अनीशः इत्युक्ते किं तत्र कस्मिंश्चित् मन्त्रे वर्तते अनीशया शोचति मुह्यमानः इति तत्र अनीशः इत्युक्ते न ईशः अनीशः इति
शोचनीयः दीनः इत्यभिप्रायः। कर्मधारय समास न कर्मधारयः तत्पुरुष समासः नन्य तत्पुरुष समास स्वीक्रियते। किन्तु कस्यचित् नाम वर्तते अनीशः इति, तस्य कोऽर्थः इति चेत् अनीशः इत्युक्ते न ईशः अनीशः इति न, तत्र बहुव्रीहि समास स्वीकार्यः। न विद्यते ईशः यस्य सः अनीशः, यस्य ईशः नास्ति सः अनीशः इति बहुव्रीहि समासः। इत्युक्ते परमेश्वरः इत्यभिप्रायः। परमेश्वरस्य अपरः ईश्वरः नास्ति। एवमेव अवरः इत्यपि इत्यत्रापि यदि तत्पुरुष समासः स्वीक्रियते तर्हि तस्य अर्थः भवेत् न वरः अवरः, नीचः इत्यभिप्रायः स्यात्। किन्तु अत्र सः अर्थः न अपेक्षितः। सः अत्र अवरः इत्युक्ते न विद्यते वरः यस्मात् सः अवरः, नाम यस्मात् महान् कोऽपि अन्यः नास्ति, यस्मात् अपि व्यापकः अन्यः नास्ति, सः अवरः इत्युक्ते अपरिच्छिन्नः इत्यभिप्रायः। अवरः इत्युक्ते अपरिच्छिन्नः, आत्मगुणेन अपरिच्छिन्नः। यद्यपि आत्मा स्वरूपेण अपरिच्छिन्नः तथापि बुद्धेर्गुणेन परिच्छिन्नवत् भाति, परिच्छिन्नवत् प्रतीयते इति अस्याः श्रुतेराशयः। ब्रह्मणश्च एवं चेत् इदानीं जीवस्य अणुत्वश्रुतेः का गतिः इत्येतत् इदानीम् उक्तम्। इदानीं ब्रह्मणः अणुत्वश्रुतेः का गतिः? क्वचित् ब्रह्मणः एव साक्षादणुत्वं श्रुतं खलु। यथा अणोरणीयान् इत्यस्ति, अणोरणीयान् महतो महीयान् अणोरणीयान् स य एषोऽणिमैतदात्म्यमिदं सर्वम्। तत्र ब्रह्मणः अणुत्वं श्रूयते, तस्य का गतिः इति चेत् तत्र अणुः इत्यस्य अल्पपरिमाणत्वम् इति अर्थः न। तर्हि अणुः इत्यस्य कोऽर्थः इति चेत् सूक्ष्मम् इत्यभिप्रायः। ब्रह्मणश्च सूक्ष्मत्वाभिप्रायेण अणुत्वव्यपदेशात्, सूक्ष्मत्वाभिप्रायेण ब्रह्मणः अणुत्वं क्वचित् श्रूयते। यथा अणोरणीयान् महतो महीयान् इत्यत्र अणोरणीयान् इत्युक्त्वा अनुपदमेव महतो महीयान् इत्युक्तं वर्तते। तस्मात् ज्ञायते अत्र अणुः इति न परिमाणस्य विवक्षा, अणुशब्देन न परिमाणविवक्षा किन्तु सूक्ष्मत्वविवक्षा इति। शेषम् अतिरोहितार्थं श्लोकस्य शेषः भागः तस्य अर्थः स्पष्टः इति अतिरोहितार्थं। तिरोहितं नाम गूढम् इत्यर्थः, लीनं। तिरोहितः अर्थः यस्य सः यस्य तत् तिरोहितार्थं। तिरोहितः अर्थः यस्य तत् तिरोहितार्थं, न तिरोहितार्थम् अतिरोहितार्थं। नाम अर्थः स्पष्टः इत्यभिप्रायः। स्पष्टत्वान्न व्याख्यानम् अपेक्षितम्।
यत्र व्याख्यानमुपेक्षितं तद्व्याख्यातम् अन्यत्तु स्पष्टम् इति न व्याख्यायते। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति। हरि ओम श्री गुरुभ्यो नमः। हरि ओम।